नमो नमः। अहं वासन्ती डफ्रापुरकर। माध्यमिकपाठ्यक्रमे विद्यमानं द्वितीयभागस्य पुत्रोऽहं पृथिव्याः इति 19तमं पाठं पाठयामि। प्राचीनकाले मनुष्यः सर्वे जीवाः च प्रकृतिमात्रा पृथिव्या सह परस्परं मोदयन्तः सुखेन निवसन्ति स्म। मनुष्यः आत्मानं मातुः प्रियं पुत्रं मन्यते स्म। माता अपि अस्मिन् प्रिये पुत्रे विशेषेण स्निह्यति स्म। मनुष्येभ्यः सर्वेभ्यः महता अभिमानेन स्वपरिचयं निवेदयति स्म यत् अहं पृथिव्याः पुत्रः अस्मि। परन्तु गच्छता कालेन मनुष्येण ज्ञातं यत् तस्य समीपे अन्यजीवानाम् अपेक्षया अधिकं किञ्चित् अस्ति। तदा मनुष्येण तत् किम् इति न ज्ञातम् आसीत्। परं कालान्तरेण तेन अवगतं यत् तस्य समीपे विशिष्टा बुद्धिः अस्ति। मन्दं मन्दं तेन तस्य बुद्धेः उपयोगः आरब्धः। तस्मात् तेन विविधाः अनुभवाः लब्धाः। तेभ्यः अनुभवेभ्यः तेन विशिष्टं ज्ञानं सम्प्राप्तं। तेन विज्ञानेन सः आत्मानं सर्वश्रेष्ठः अहम् इति मन्यमानः सर्वेषाम् अपमानं कर्तुम् आरभत। अस्मात् अहङ्कारात् सः मनुष्यः मातुः दूरं गतः। स्वार्थाय मातुः निष्पीडनम् आरब्धवान्। तथापि प्राचीनवचनानुगुणं कुपुत्रो जायते क्वचिदपि कुमाता न जायते। अतः मनुष्यः यद्यपि प्रकृतिमातरं पीडयन् आसीत् तथापि सा स्वपुत्रं मनुष्यं पीडयितुं न इच्छति स्म। तस्याः यत्किमपि आसीत् सा तत् सर्वं पुत्राय दातुम् आरभत। तथापि पुत्रः परितुष्टः न आसीत्। अन्ततो परिणामरूपेण पृथिव्याः शरीरस्वास्थ्यं मनस्वास्थ्यं च असन्तुलितम् अभवत्। मातुः अस्वास्थ्यस्य दुष्परिणामाः मनुष्यस्य अपि हानिम् अकुर्वन्। तदा तेन ज्ञातं यत् मया मम माता पीडिता, तस्यैव एते दुष्परिणामाः सन्ति। त्रयाणां जगतां स्वामी अपि मातरं विना याचकः एव। एतादृशज्ञानप्राप्तेः कारणात् सः पुनः मातुः सेवां कर्तुम् आरब्धवान्। किं भवद्भिः अवगतम्? एषा कथा केषामस्ति? आम्, अस्माकं मानवानां, यैः अस्माकं माता पृथिवी प्रदूषिता कृता अस्ति। इदानीम् अस्माकम् एव एतत् दायित्वं यत् वयं पुनः तां तस्याः प्राचीनवैभवं प्रति नयामः। एतदर्थम् अस्माभिः महान्तः प्रयत्नाः करणीयाः सन्ति। प्राचीनकालात् मनुष्यस्य पृथिव्याः च सम्बन्धः मातापुत्रयोः एव अस्ति। अतः संस्कृतवाङ्मये अपि प्रकृतिसंरक्षणस्य सन्दर्भाः प्राप्यन्ते। अस्मिन् पाठे वयं प्रकृतिसंरक्षणसम्बन्धितान् श्लोकान् पठामः। ये श्लोकाः अस्मान् वातावरणस्य शुद्धिं तथा प्रकृतिसंरक्षणं पाठयन्ति। पाठस्य पठनात् पूर्वं वयम् एतं पाठं किमर्थं पठामः तत् अवगच्छामः। उद्देश्यानि। प्रथमम् उद्देश्यम् अस्माभिः पर्यावरणस्य रक्षणस्य उपायाः चिन्तनीयाः। ते उपायाः अस्माकं जीवने उपयोक्तव्याः
च। छात्राः पाठगतपद्यानां सस्वरं पाठं कर्तुं शक्नुयुः। पद्यानां पठनेन उच्चारेषु स्पष्टता भवति। तृतीयम् उद्देश्यं संस्कृतपद्यानां शब्दरचना क्रमेण न भवति। यदा तां शब्दरचनां वयम् अर्थानुक्रमेण लिखामः तदा सः अन्वयः कथ्यते। छात्राः स्वयं पद्यानाम् अन्वयं कर्तुं शक्नुयुः। चतुर्थम् उद्देश्यं छात्राः श्लोकभावस्य आधारेण प्रश्ननिर्माणं कर्तुं शक्नुयुः। पञ्चमम् उद्देश्यम् अस्मिन् पाठे वयं बहुव्रीहिसमासं पठामः। तस्य पठनानन्तरं छात्राः बहुव्रीहिसमस्तपदानां विग्रहं करिष्यन्ति। षष्ठम् उद्देश्यं पाठे आगतानां विशेषणानां चयनं कृत्वा तेषां विशेष्यपदैः सह योजनं करिष्यन्ति। तस्मात् छात्राः पूर्वं विशेषणविशेष्यभावस्य महत्त्वम् अवगमिष्यन्ति। पाठस्य आरम्भात् पूर्वं दत्तं क्रियाकलापस्य चित्राधारितानां प्रश्नानाम् उत्तराणि चिन्तयामः। प्रश्नः 19.1 चित्रं दृष्ट्वा निम्नलिखितानां प्रश्नानाम् उत्तराणि लेख्यानि। क पर्यावरणसम्बद्धानि कासाञ्चित् तिसॄणां प्राकृतिकघटकानां नामानि लिख्यन्ताम्। उत्तरं वृक्षाः, वायुः, आकाशः इत्यादीनि। ख प्राकृतिकपर्यावरणप्रदूषणस्य किमपि कारणद्वयं लिख्यन्ताम्। उत्तरं प्रथमं कारणं यन्त्रागारात् तथा वाहनात् उत्सृजत् दूषितवायुः, तस्मात् वायुप्रदूषणं भवति। द्वितीयं वृक्षाणां कर्तनेन यन्त्रागाराणां निर्मितिः क्रियते, तस्मात् पर्यावरणस्य असन्तुलनं भवति। ग अत्र ध्वनिप्रदूषणस्य किम् उपकरणं दर्शितम्? उत्तरं ध्वनिप्रदूषणस्य उपकरणम् अस्ति एकं वाहनं, द्वितीयं यन्त्रागारः। इदानीं वयं पुत्रोऽहं पृथिव्याः एतस्य पाठस्य प्रथमम् एकांशं पठामः। एषः पाठः पद्यात्मकः अस्ति। एतानि सुभाषितानि विभिन्नग्रन्थेभ्यः उद्धृत्य अस्माकं ज्ञानवृद्धये सङ्कलितानि सन्ति। अतः पूर्वं श्लोकस्य प्रस्तावनां वदामि, अनन्तरं श्लोकं सस्वरं गायामि, अनन्तरं श्लोकं पदच्छेदं कृत्वा पठामि, अन्वयं कथयामि, तदनन्तरं श्लोकस्य शब्दानाम् अर्थं निवेदयामि, सरलार्थम् उक्त्वा हिन्दीभाषया अनुवादं वदामि, तथा श्लोकस्य भावार्थम् अपि स्पष्टं करोमि। प्रथमः श्लोकः वेदव्यासविरचितः अस्ति। मत्स्यपुराणात् उद्धृतः अस्ति। अस्मिन् श्लोके तेन वृक्षाणां महत्त्वं वर्णितम् अस्ति। श्लोकः दशकूपसमावापि दशवापी समो ह्रदः, दशरथसमो पुत्रः दशपुत्रसमो द्रुमः। पदच्छेदः दशकूपसमा वापी, दशवापी समा ह्रदः, दशरथसमः पुत्रः, दशपुत्रसमः द्रुमः। अन्वयः वापी
दशकूपसमा भवति। ह्रदः दशवापि समः भवति। पुत्रः दशह्रदसमः भवति। द्रुमः दशपुत्रसमः भवति। शब्दार्थाः। प्रथमः दशकूप 10 कुएं। द्वितीयः समः बराबर। वापी बावड़ी। चतुर्थः ह्रदः तालाब। पंचमः द्रुमः वृक्ष अथवा पेड़। सरलार्थः। दशकूपाः इव एका वापी भवति। दशवाप्यः इव एकः ह्रदः भवति। दशह्रदाः इव एकः पुत्रः भवति। दशपुत्राः इव एकः द्रुमः भवति। हिंदी अनुवादः। 10 कुओं के समान एक बावड़ी होती है। 10 बावड़ियों के समान एक तालाब होता है। 10 तालाबों के समान एक पुत्र होता है और 10 पुत्रों के समान एक पेड़ होता है। भावार्थः। मानवानाम् अपेक्षया अपि वृक्षाणां महत्वम् अधिकं वर्तते। तस्मात् अस्मिन् श्लोके क्रमेण किम् अधिकं महत्वम् आवहति तस्य क्रमः दत्तः अस्ति। यथा वापी कूपः च जलार्थं महत्वपूर्णौ स्तः। पुत्रः वंशवृद्धये महत्वपूर्णः अस्ति, किन्तु तस्मात् अपि महत्वपूर्णः द्रुमः अस्ति। अस्मात् श्लोकात् सुभाषितकारः ज्ञापयितुम् इच्छति यत् वृक्षाः सन्ति तदा एव मनुष्यजीवनम् आनन्दमयं भवेत्। वृक्षेभ्यः वयं शुद्धं वायुं, छायां, फलादिकं प्राप्नुमः। जलं, वृक्षाः, मानवाः सर्वे एव प्रकृतेः उपयुक्तानि अंगानि सन्ति। व्याकरणबिन्दवः। समासः। प्रथमः समासः दशकूपसमा। दशभिः कूपैः समा। तृतीया तत्पुरुषः। द्वितीयः समासः दशवापि समः। दशभिः वापिभिः समः। तृतीया तत्पुरुषः। तृतीयः समासः दशह्रदसमः। दशभिः ह्रदैः समः। तृतीया तत्पुरुषः। चतुर्थः समासः दशपुत्रसमः। दशभिः पुत्रैः समः। तृतीया तत्पुरुषसमासः। संधिविच्छेदः। दशवापि समो ह्रदः। दशवापि समः ह्रदः। पदपरिचयः। प्रथमं वापी। मूलशब्दः वापी। स्त्रीलिङ्गं। प्रथमा विभक्तिः एकवचनं। द्वितीयं ह्रदः। ह्रद पुल्लिङ्गं। प्रथमा विभक्तिः एकवचनम्। अस्माकं पुराणसाहित्ये अपि अनेके उत्तमाः पर्यावरणसंरक्षकाः विचाराः सन्ति खलु। अधुना द्वितीयं श्लोकं पठामः। एषः श्लोकः महाभारतस्य अनुशासनपर्वणः स्वीकृतः अस्ति, यत्र गोदानफलप्रशंसा कृता अस्ति। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। पदच्छेदः। घृतक्षीरप्रदाः गावः घृतयोन्यः घृत उद्भवाः घृतनद्यः घृत आवर्ताः ताः मे सन्तु
सदा गृहे। अन्वयः गावः घृतक्षीरप्रदाः घृतयोन्यः घृत उद्भवाः सन्ति। ताः घृतनद्यः घृत आवर्ताः सन्ति। एवं भूताः गावः सदा मे गृहे सन्तु। शब्दार्थाः। प्रथमः घृतयोन्यः, घी के उत्पत्ति स्थान। द्वितीयः घृतनद्यः, घी की नदियाँ। घृत उद्भवाः, घी से ही जो उत्पन्न हुई है। चतुर्थः घृत आवर्ताः, घी के भंवरे जिसमें पड़ते हैं ऐसी। सरलार्थः याः घृतस्य उत्पत्तिस्थानं सन्ति येभ्यः घृतं निर्मीयते ताः धेनवः मनुष्येभ्यः दुग्धं घृतञ्च यच्छन्ति। ताः धेनवः घृतस्य नद्यः इव सन्ति यासु घृतस्य आवर्ताः सन्ति। एतादृशाः धेनवः सर्वदा मम गृहे निवासं कुर्वन्तु। हिंदी अनुवादः। गाय दूध और घी देती है। वे घी का उत्पत्ति स्थान है। वे घी का निर्माण करने वाली है। वे घी की नदियाँ है जिसमें घी के भंवरे पड़ते हैं। ऐसी गाय हमेशा मेरे घर में रहे। भावार्थः प्राचीन कालात् आधुनिक कालपर्यन्तम् उत्तमधेनूनां महत्वं निर्विवादं वर्तते। धेनूनां पंचगव्यं यथा दुग्धं, घृतं, दधि, गोमूत्रं, गोमयः च अतीव औषधिः विद्यते। दुग्धं, घृतं, दधि शरीर स्वास्थ्याय अतीव उपयुक्तं भवति। तथा गोमूत्रं, गोमयः च वातावरण शुद्ध्यर्थम् उपयुज्यते। अत्र गवां, धेनूनां, घृतस्य च आवश्यकता वर्णिता अस्ति। तस्मात् सुभाषितकारः देवं प्रार्थयते यत् एतादृशाः उपयुक्ताः धेनवः सर्वदा मम गृहे भूत्वा मम साहाय्यं कुर्वन्तु। व्याकरणबिन्दवः। समासः। प्रथमः समासः घृतक्षीरप्रदाः। घृतं क्षीरञ्च प्रददाति। उपपद तत्पुरुष समासः। द्वितीयं घृतयोन्यः। घृतस्य योन्यः। षष्ठी तत्पुरुष समासः। तृतीयं घृतोद्भवाः। घृतस्य उद्भवाः। षष्ठी तत्पुरुष समासः। घृतस्य उद्भवः उत्पत्तिः भवति याभ्यः ताः। बहुव्रीहि समासः। संधिविच्छेदः। प्रथमः घृतोद्भवाः। घृत अधिक उद्भवाः। द्वितीयं घृतावर्तास्तामे। घृत अधिक आवर्ताः अधिक ताः अधिक मे। पदपरिचयः। गावः। मूलशब्दः गो। स्त्रीलिंगं। प्रथमा विभक्तिः बहुवचनम्। द्वितीयः पदपरिचयः मे। अस्मत् सर्वनाम त्रिषु लिंगेषु समानं। षष्ठी विभक्तिः वैकल्पिकरूपम्। तृतीयं घृतयोन्यः। मूलशब्दः घृतयोनि। स्त्रीलिंगं। प्रथमा विभक्तिः बहुवचनम्।
इदानीं तृतीयं श्लोकं पठामः। एषः श्लोकः अपि महाभारतस्य शान्तिपर्वणः गृहीतः अस्ति। अत्र वृक्षाणां महत्त्वं स्पष्टं कृतम् अस्ति। पुण्यापुण्यैस्तथा गन्धैर्धूपैश्च विविधैरपि अरोगाः पुष्पिताः सन्ति तस्माज्जिघ्रन्ति पादपाः। पदच्छेदः। पुण्य अपुण्यैः तथा गन्धैः धूपैः च विविधैः अपि अरोगाः पुष्पिताः सन्ति तस्मात् जिघ्रन्ति पादपाः। अन्वयः। पुण्य अपुण्यैः तथा विविधैः अपि गन्धैः धूपैः सहिताः अरोगाः पुष्पिताः पादपाः सन्ति तस्मात् जिघ्रन्ति च। शब्दार्थाः। प्रथमः पुण्य अपुण्यैः, पवित्र तथा अपवित्र करने वाले, अच्छे या बुरे। द्वितीयः शब्दार्थः गन्धैः धूपैः, गंध और धूप से। अरोगाः निरोग, पुष्पिताः पादपाः कुसुमित वृक्ष। पंचमः शब्दार्थः जिघ्रन्ति, सूंघते हैं। सरलार्थः उत्तमैः अथवा अनुत्तमैः विविधैः गन्धैः धूपैः च वृक्षाः रोगविरहिताः कुसुमिताः च भवन्ति। अस्य अर्थः अस्ति यत् वृक्षाः विविधगन्धान् जिघ्रन्ति। हिंदी अनुवादः। अच्छी बुरी विविध प्रकार के गंध और धूप से वृक्ष स्वस्थ यानी रोग विरहित और कुसुमित होते हैं। इसका मतलब वे सूंघते हैं और अच्छे बुरे गंधों का उन पर असर होता है। ये एक जीवधारी होने का लक्षण है। भावार्थः वृक्षाः सजीवाः सन्ति। एतत् उदाहरणेन सह स्पष्टं कृतम् अस्ति अस्मिन् श्लोके। तस्मात् वृक्षाणाम् आदरः आरोपणं संवर्धनं च अस्माकं कर्तव्यम्। अस्मिन् श्लोके उक्तम् अस्ति यत् यथा मनुष्ये विविध गन्धानां परिणामः भवति तथैव तादृशः परिणामः वृक्षेषु अपि भवति। मनुष्यस्य रोगनिवारणार्थं गन्धप्रक्रियाः अपि क्रियन्ते। तथैव वृक्षाः अपि गन्धं घ्रातुं शक्नुवन्ति। यथा मनुष्याणां ज्ञानेन्द्रियाणि भवन्ति तथैव वृक्षाणाम् अपि भवन्ति। यैः ज्ञानेन्द्रियैः वृक्षाः अपि मनुष्यः इव ज्ञानं ग्रहीतुं समर्थाः भवन्ति। व्याकरणबिन्दवः। प्रथमः समासः। प्रथमः पुण्यापुण्यैः, पुण्यम् अपुण्यञ्च तैः, द्वन्द्वसमासः। द्वितीयम् अरोगाः, न रोगाः, नय तत्पुरुषसमासः। पादपाः, पादैः पिबन्ति इति, उपपद तत्पुरुषसमासः। संधिविच्छेदः पुण्यापुण्यैस्तथा, पुण्य अधिक अपुण्यैः अधिक तथा। द्वितीयः गन्धैर्धूपैश्च, गन्धैः अधिक धूपैः अधिक च। तृतीयं
विविधैरपि, विविधैः अधिक अपि। चतुर्थं तस्मात् जिघ्रन्ति, तस्मात् अधिक जिघ्रन्ति। पदपरिचयः गन्धैः, मूलशब्दः गन्ध, पुल्लिङ्गं, तृतीया विभक्तिः बहुवचनं। जिघ्रन्ति मूलधातुः घ्रा, तृतीयगणः, परस्मैपदं, लट् लकारः, प्रथमपुरुषः, बहुवचनं। प्रथम एकांशस्य अन्तिमः इत्युक्ते चतुर्थः श्लोकः अपि महाभारतस्य शान्तिपर्वणः एव संगृहीतः अस्ति। एषः श्लोकः पाठस्य तृतीयश्लोकस्य अनुवर्तनम् अस्ति। इदानीम् एतस्य श्लोकस्य विवरणम् अवगच्छामः। ऊष्मतो म्लायते वर्णस्त्वक्फलं पुष्पमेवं च ग्लायते शीर्यते चापि स्पर्शस्तेनात्र विद्यते। पदच्छेदः ऊष्मतः म्लायते वर्णः त्वक् फलं पुष्पम् एवं च ग्लायते शीर्यते च अपि स्पर्शः तेन अत्र विद्यते। अन्वयः ऊष्मतः फलं पुष्पम् एवं च त्वक् वर्णः म्लायते शीर्यते च। अत्र तेन ज्ञायते यत् अस्य स्पर्शः अपि विद्यते। शब्दार्थाः प्रथमम् ऊष्मतः गर्मी से, म्लायते मुरझा जाते हैं। तृतीयः शब्दार्थः त्वक् छाल, शीर्यते गल जाते हैं। सरलार्थः यथा मनुष्यः सूर्यस्य उष्णताकारणात् म्लानः भवति तथैव सूर्यस्य उष्णतया वृक्षस्य त्वक्, पुष्पाणि, फलानि च म्लानानि शीर्णानि च भवन्ति। एतस्य अर्थः एवम् अस्ति यत् मानवः इव वृक्षस्य अपि स्पर्शज्ञानं भवति। हिंदी अनुवादः जैसे गर्मी के दिनों में सूरज की प्रखर किरणों से हमारा चेहरा मुरझा जाता है, वैसे ही वृक्ष की त्वचा, फल, फूल भी मुरझाकर शीर्ण हो जाते हैं। इससे ये समझ आता है कि मनुष्यों की तरह वृक्षों की भी त्वक एक इंद्रिय है। ये समझना चाहिए। भावार्थः यथा अस्माभिः गतश्लोके ज्ञातं यत् वृक्षाणां घ्राणेन्द्रियं भवति तथैव सुभाषितकारः सप्रयोगम् इदं ज्ञापयति यत् यथा सूर्यस्य प्रकाशस्य परिणामः मानवेषु भवति तथैव सः वृक्षेषु अपि भवति। तस्मात् दीर्घकालं जलं न प्राप्तवन्तः वृक्षाः म्लानाः एवं शीर्णाः भवन्ति। एतस्मात् अस्माभिः विश्वसनीयम् एव यत् वृक्षाणाम् अपि त्वगिन्द्रियाणि भवन्ति। महाभारते उक्तः एषः विचारः सत्यमेव अस्मान् चिन्तयितुं प्रेरयति खलु। देर से आए लेकिन दुरुस्त आए, ऐसा सोच के तो हमें वृक्ष लगाने चाहिए और उनका संगोपन एवं संवर्धन करना चाहिए। संधि विच्छेद उष्मतो म्लायते, उष्मतः अधिक म्लायते। द्वितीयं वर्णस्त्वक्, वर्णः अधिक त्वक्। तृतीयं पुष्पमेवं,
पुष्पम अधिक एवं। चतुर्थम चापि च अधिक अपि। पंचमम स्पर्शस्तेनात्र स्पर्शः अधिक तेन अधिक अत्र। पदपरिचयः। प्रथमं म्लायते मूलधातुः म्लै कर्मवाच्यं लट्लकारः प्रथमपुरुषः एकवचनं। द्वितीयं शीर्यते मूलधातुः श्रु कर्मवाच्यं लट्लकारः प्रथमपुरुषः एकवचनं। तृतीयं ग्लायते मूलधातुः ग्लै कर्मवाच्यं लट्लकारः प्रथमपुरुषः एकवचनं। चतुर्थं विद्यते मूलधातुः विद चतुर्थगणः आत्मनेपदं लट्लकारः प्रथमपुरुषः एकवचनम्। एवं अस्माभिः प्रथम एकांशस्य 4 श्लोकाः पठिताः, यत्र वृक्षाणां धेनूनां विषये प्राचीनग्रन्थेषु आगतानि सुभाषितानि दत्तानि सन्ति। तानि अस्मान् पर्यावरणसंरक्षणाय प्रेरयन्ति। एतां प्रेरणां मनसि निधाय इदानीं वयम् अद्यतनीयं पाठनं समापयामः। धन्यवादाः।